पुरतः कदा नु करवै पुरवैरिविमर्दपुलकिताङ्गलतां पुनतीं काञ्चीदेशं पुष्पायुधवीर्यसरसपरिपाटीं पुण्या कापि पुरन्ध्री पुङ्खितकन्दर्पसम्पदा वपुषा पुलिनचरीकम्पायाः पुरमथनं पुलकनिचुलितं कुरुते तनिमाद्वैतवलग्नं तरुणारुणसम्प्रदायतनुलेखं तटसीमनिकम्पायाः तरुणिमसर्वस्वमाद्यमद्राक्षम् पौष्टिककर्मविपाकं पौष्पशरं सविधसीम्निकम्पायाः अद्राक्षमात्तयौवनम् अभ्युदयं किञ्चिदर्धशशिमौळेः संश्रितकाञ्चीदेशे सरसिजदौर्भाग्यजाग्रदुत्तंसे संविन्मये विलीये सारस्वतपुरुषकारसाम्राज्ये मोदितमधुकरविशिखं स्वादिमसमुदायसारकोदण्डम् आदृतकाञ्चीखेलनम् आदिममारुण्यभेदमाकलये उररीकृतकाञ्चीपुरीम् उपनिषदरविन्दकुहरमधुधाराम् उन्नम्रस्तनकलशीम् उत्सवलहरीमुपास्महे शम्भोः एडशिशुदीर्घलोचनं येनः परिपन्थि सन्ततं नमताम् एकाम्रनाथजीवितम् एवं पददूरमेकमवलम्बे स्वयमानमुखं काञ्चीम् अयमानं कमपि देवताभेदं दयमानं वीक्ष्य मुहुः वयमानन्दामृताम्बुधौ मग्नाः कुतुकजुषिकाञ्चिदेशे कुमुदतपोराशिपाकशेखरिते कुरुते जनो मनोऽयं कुलगिरिपरिबृढकुलैकमणिदीपे